श्री गोदा चतुश्लोकी। नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुको माल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चितां मामपाङ्गैः। नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुको माल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चितां मामपाङ्गैः। माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेत् यतिशेखरः प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनयाः त्वदुक्तिसरसस्तन्येन संवर्धिताः गोदादेवी कथं त्वमन्यसुलभा साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्ट्वैव सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः। आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषोः आनन्दस्य परम्परामनुगुणामारामशैलेशितुः तद्दोर्मध्यकिरीटकोटिघटित स्वोच्छिष्टकस्तूरिका माल्यामोदः समेधितात्मविभवां गोदामुदारां स्तुमः। आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषोः आनन्दस्य परम्परामनुगुणामारामशैलेशितुः तद्दोर्मध्यकिरीटकोटिघटित स्वोच्छिष्टकस्तूरिका माल्यामोदः समेधितात्मविभवां गोदामुदारां स्तुमः।